प्रियमित्राणि नमो नमः। अष्टमकक्षायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् एकादशपाठस्य तृतीयं भागं पठिष्यामः। पाठस्य नाम अस्ति सावित्रीबाई फुले इति। पाठस्य द्वितीये भागे अस्माभिः पठितं यत् महाराष्ट्रप्रदेशस्य प्रथमा महिला शिक्षिका सावित्री सामाजिककुरीतीनां घोरं विरोधं कृतवती। विधवानां शिरोमुण्डनस्य समाधानाय सा साक्षात् नापितैः मिलितवती। तस्याः मेलनेन कः प्रभावः जातः, पुनः च सा किं किं कृतवती इति सर्वम् अस्मिन् भागे अधुना पठामः। अधुना अग्रिमं वाक्यं पश्यामः। फलतः केचन नापिताः अस्यां रूढौ सहभागिताम् अत्यजन्। एकदा सावित्र्या मार्गे दृष्टं यत् कूपं निकषा शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म। आदौ शब्दार्थान् जानीमः। फलतः इति अव्ययपदं वर्तते, परिणामतः इत्यर्थः। केचन इति अव्ययपदं वर्तते, केचित् इत्यर्थः। नापिताः इत्यत्र नापित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति। केशकर्तकाः इत्यर्थः। अस्याम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं सप्तमी विभक्तिः एकवचनं च अस्ति। एतस्याम् इत्यर्थः। रूढौ इत्यत्र रूढि इति इकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् शिरोमुण्डनस्य परम्परायाम्। सहभागिताम् इत्यत्र सहभागिता इति आकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति, सहभागम् इत्यर्थः। अत्यजन् इत्यत्र त्यज् धातुः लङ्लकारः प्रथमपुरुषः बहुवचनं च वर्तते, त्यक्तवन्तः इत्यर्थः। एकदा इति अव्ययपदं वर्तते, एकस्मिन् काले इत्यर्थः। मार्गे इत्यत्र मार्ग इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति, पथि इत्यर्थः। दृष्टम् इत्यत्र दृश् धातुः त प्रत्ययः च अस्ति, अवलोकितम् इत्यर्थः। यत् इति अव्ययपदम् अस्ति, कि इति हिन्द्यर्थः। कूपम् इत्यत्र कूप इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च वर्तते, जलस्रोतम् इत्यर्थः। कुएं के इति हिन्द्यर्थः। निकषा इति अव्ययपदं वर्तते, समीपम् इत्यर्थः। शीर्णवस्त्रावृताः इत्यत्र शीर्णवस्त्रावृता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति, अर्थात् शीर्णवस्त्रैः आवृताः। फटे वस्त्रो वाली इति हिन्द्यर्थः। तथा कथिताः इत्यत्र तथा कथिता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति, तथा उक्ताः इत्यर्थः।
तथा कथिताः इति पदं नार्यः इति पदस्य विशेषणं वर्तते। नार्यः इति पदं विशेष्यम् अस्ति। निम्नजातीयाः इत्यत्र निम्नजातीया इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः बहुवचनं च अस्ति। एतत् पदम् अपि नार्यः इति पदस्य विशेषणं वर्तते। काश्चित् इति अव्ययपदं वर्तते। कोयि इति हिन्द्यर्थः। नार्यः इत्यत्र नारी इति ईकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः बहुवचनं च अस्ति। स्त्रियः इत्यर्थः। जलम् इत्यत्र जल इति अकारान्तनपुंसकलिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं च अस्ति। नीरम् इत्यर्थः। पातुम् इत्यत्र पा धातुः तुमुन् प्रत्ययः च वर्तते। पानार्थम् इत्यर्थः। याचन्ते इत्यत्र याच् धातुः लट् लकारः प्रथमपुरुषः बहुवचनं च वर्तते। याचनां कुर्वन्ति इत्यर्थः। स्म इति भूतकालार्थबोधकम् अव्ययपदम् अस्ति। था इति हिन्द्यर्थः। अधुना प्रश्नोत्तरमाध्यमेन वाक्यस्य भावम् अवगच्छामः। अत्यजन् अर्थात् त्यक्तवन्तः अथवा त्यक्तवत्यः। के अत्यजन्? नापिताः अत्यजन्। नापिताः काम् अत्यजन्? नापिताः सहभागिताम् अत्यजन्। नापिताः कुत्र सहभागिताम् अत्यजन्? नापिताः अस्यां रूढौ सहभागिताम् अत्यजन्। कथं नापिताः अस्यां रूढौ सहभागिताम् अत्यजन्? फलतः नापिताः अस्यां रूढौ सहभागिताम् अत्यजन्। फलतः कति नापिताः अस्यां रूढौ सहभागिताम् अत्यजन्? फलतः केचन नापिताः अस्यां रूढौ सहभागिताम् अत्यजन्। वाक्ये अस्याम् इति पदेन कः अभिप्रायः? वाक्ये अस्याम् इति पदेन महिलानां शिरोमुण्डनस्य रूढौ इति अभिप्रायः वर्तते। याचन्ते स्म अर्थात् याचनां कुर्वन्ति स्म। नार्यः किं याचन्ते स्म? नार्यः जलं याचन्ते स्म। नार्यः किमर्थं जलं याचन्ते स्म? नार्यः पातुं जलं याचन्ते स्म। कीदृश्यः नार्यः जलं पातुं याचन्ते स्म? निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म। कीदृश्यः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म? तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म। पुनः च कीदृश्यः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म? शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म। पुत्रशीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म।
कूपं निकषा शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म। कूपं निकषा शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म इति कया दृष्टम्? कूपं निकषा शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म इति सावित्र्या दृष्टम्। कूपं निकषा शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म इति सावित्र्या कुत्र दृष्टम्? कूपं निकषा शीर्णवस्त्रावृताः तथा कथिताः निम्नजातीयाः काश्चित् नार्यः जलं पातुं याचन्ते स्म इति सावित्र्या मार्गे दृष्टम्। अधुना अग्रिमं वाक्यं पश्यामः। उच्चवर्गीयाः उपहासं कुर्वन्तः कूपात् जलोद्धरणम् अवारयन्। सावित्री एतत् अपमानं सोढुं न शक्नोत्। अधुना शब्दार्थान् जानीमः। उच्चवर्गीयाः इत्यत्र उच्चवर्गीय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति। उच्चवर्गस्य जनाः इत्यर्थः। उपहासम् इत्यत्र उपहास इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च वर्तते। व्यङ्ग्यपूर्णहासः इत्यर्थः। कुर्वन्तः इत्यत्र कृ धातुः शत्रुप्रत्ययः पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनं च वर्तते। कर्ते हुए इति हिन्द्यर्थः। कूपात् इत्यत्र कूप इति अकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तिः एकवचनं च अस्ति। कुएं से इति हिन्द्यर्थः। जलोद्धरणम् इत्यत्र जलोद्धरण इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। जलस्य निष्कासनम् इत्यर्थः। अवारयन् इत्यत्र वृ धातुः लङ् लकारः प्रथमपुरुषः बहुवचनं च अस्ति। निषेधं कृतवन्तः इत्यर्थः। एतत् इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः नपुंसकलिङ्गं द्वितीया विभक्तिः एकवचनं च अस्ति। इदम् इत्यर्थः। अपमानम् इत्यत्र अपमान इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। अवमाननम् इत्यर्थः। सोढुम् इत्यत्र सः धातुः तुमुन् प्रत्यये कृते सोढुम् इति रूपं भवति। सहनं कर्तुम् इत्यर्थः। न इति निषेधात्मकम् अव्ययम् अस्ति। न हि इत्यर्थः। अशक्नोत् इत्यत्र शक् धातुः लङ् लकारः प्रथमपुरुषः एकवचनं च अस्ति। शक्तवती इत्यर्थः। अधुना भावम् अवगच्छामः। अवारयन् अर्थात् निषेधम् अकुर्वन्। किम् अवारयन्? जलोद्धरणम् अवारयन्। कस्मात् जलोद्धरणम् अवारयन्? कूपात् जलोद्धरणम् अवारयन्। किं कुर्वन्तः जलोद्धरणम् अवारयन्?
उपहासं कुर्वन्तः जलोद्धरणम् अवारयन्। के उपहासं कुर्वन्तः जलोद्धरणम् अवारयन्? उच्चवर्गीयाः उपहासं कुर्वन्तः जलोद्धरणम् अवारयन्। न अशक्नोत् अर्थात् न शक्तवती। का न अशक्नोत्? सावित्री न अशक्नोत्। सावित्री किं कर्तुं न अशक्नोत्? सावित्री सोढुं न अशक्नोत्। सावित्री किं सोढुं न अशक्नोत्? सावित्री अपमानं सोढुं न अशक्नोत्। वाक्ये अवारयन् इति क्रियापदस्य कर्तृपदं किं वर्तते? वाक्ये अवारयन् इति क्रियापदस्य कर्तृपदम् उच्चवर्गीयाः इति वर्तते। वाक्ये एतत् इति सर्वनामपदं कस्य कृते प्रयुक्तम्? वाक्ये एतत् इति सर्वनामपदम् अपमानम् इति पदस्य कृते प्रयुक्तम्। अधुना अग्रिमं वाक्यं पश्यामः। सा ताः स्त्रियः निजगृहं नीतवती। तडागं दर्शयित्वा अकथयत् च यत् यथेष्टं जलं नयत। इदानीं शब्दार्थान् जानीमः। सा इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् सावित्री। ताः इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं द्वितीया विभक्तिः बहुवचनं च अस्ति। अर्थात् स्त्रियः। स्त्रियः इत्यत्र स्त्री इति ईकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनं च अस्ति। नारीः इत्यर्थः। निजगृहम् इत्यत्र निजगृह इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। स्वनिकेतनम् इत्यर्थः। नीतवती इत्यत्र नी धातुः क्तवतु प्रत्यये कृते स्त्रीलिङ्गं प्रथमा विभक्तौ एकवचने नीतवती इति रूपं भवति। स्वगृहं नयति इति भावः। तडागम् इत्यत्र तडाग इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। जलाशयम् इत्यर्थः। दर्शयित्वा इत्यत्र दृश् धातुः निच् तथा क्त्वा प्रत्ययौ स्तः। एतत् अव्ययपदम् अस्ति। दर्शनं कारयित्वा इत्यर्थः। अकथयत् इत्यत्र कथ् धातुः लङ् लकारः प्रथमपुरुषः एकवचनं च वर्तते। कथितवती अथवा कथितवान् इत्यर्थः। यथेष्टम् इति अव्ययपदं वर्तते। इच्छानुसारम् इत्यर्थः। जलम् इत्यत्र जल इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च वर्तते। उदकम् इत्यर्थः। नयत इत्यत्र नी धातुः लोट् लकारः मध्यमपुरुषः बहुवचनं च वर्तते। स्वीकुर्वन्तु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन वाक्यस्य भावम् अवगच्छामः। नीतवती अर्थात् अनयत्। का नीतवती? सा नीतवती। वाक्ये सा इति पदं कस्यै प्रयुक्तम्? वाक्ये स इति पदं सावित्र्यै प्रयुक्तम्। सावित्री काः नीतवती? सावित्री ताः नीतवती। सावित्री ताः काः नीतवती? सावित्री
ताः स्त्रियः नीतवती। सावित्री ताः स्त्रियः कुत्र नीतवती? सावित्री ताः स्त्रियः निजगृहं नीतवती। अकथयत् अर्थात् उक्तवती। का अकथयत्? सावित्री अकथयत्। सावित्री किं कृत्वा अकथयत्? सावित्री दर्शयित्वा अकथयत्। सावित्री कं दर्शयित्वा अकथयत्? सावित्री तडागं दर्शयित्वा अकथयत्। सावित्री तडागं दर्शयित्वा किम् अकथयत्? सावित्री तडागं दर्शयित्वा अकथयत् च यत् यथेष्टं जलं नयत इति। अधुना अग्रे पश्यन्तु। सार्वजनिकोऽयं तडागः। अस्मात् जलग्रहणे नास्ति जातिबन्धनं। तया मनुष्याणां समानतायाः स्वतन्त्रतायाश्च पक्षः सर्वदा सर्वथा समर्थितः। अधुना वाक्यानां शब्दार्थान् जानीमः। सार्वजनिकः इत्यत्र सार्वजनिक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति, अर्थात् सर्वेषाम् उपयोगाय। अयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनं च अस्ति। एषः इत्यर्थः। तडागः इत्यत्र तडाग इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। जलाशयः इत्यर्थः। अस्मात् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं पञ्चमी विभक्तिः एकवचनं च वर्तते। एतस्मात् इत्यर्थः। जलग्रहणे इत्यत्र जलग्रहण इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। जलस्य स्वीकरणे इत्यर्थः। न इति निषेधात्मकम् अव्ययं वर्तते। नहि इत्यर्थः। अस्ति इत्यत्र अस् इति धातुः लट् लकारः प्रथमपुरुषः एकवचनं च अस्ति। वर्तते इत्यर्थः। जातिबन्धनम् इत्यत्र जातिबन्धन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। जातिवादस्य बन्धनम् इत्यर्थः। तया इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं तृतीया विभक्तिः एकवचनं च अस्ति, अर्थात् सावित्र्या। मनुष्याणाम् इत्यत्र मनुष्य इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं च अस्ति। मानवानाम् इत्यर्थः। समानतायाः इत्यत्र समानता इति आकारान्तस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। समानभावस्य इत्यर्थः। स्वतन्त्रतायाः इत्यत्र स्वतन्त्रता इति आकारान्तस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति, अर्थात् स्वतन्त्रभावस्य। पक्षः इत्यत्र पक्ष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति, अर्थात् विचारः। सर्वदा इति अव्ययपदं वर्तते। सदा इत्यर्थः। सर्वथा इति अव्ययपदं वर्तते। सर्वप्रकारेण इत्यर्थः। समर्थितः इत्यत्र समर्थित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति।
समर्थनं कृतम् इत्यर्थः। इदानीं प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावम् अवगच्छामः। अस्ति अर्थात् वर्तते। अयं कः अस्ति? अयं तडागः अस्ति। अयं कीदृशः तडागः अस्ति? अयं सार्वजनिकः तडागः अस्ति। न अस्ति, न वर्तते। किं न अस्ति? जातिबन्धनं न अस्ति। कस्मिन् कार्ये जातिबन्धनं न अस्ति? जलग्रहणे जातिबन्धनं न अस्ति। कस्मात् जलग्रहणे जातिबन्धनं न अस्ति? अस्मात् जलग्रहणे जातिबन्धनं न अस्ति। अत्र वाक्ये अस्मात् इति पदं कस्य कृते प्रयुक्तं वर्तते? अत्र वाक्ये अस्मात् इति पदं कूपस्य कृते प्रयुक्तं वर्तते। समर्थितः, समर्थनं कृतम्। कः समर्थितः? पक्षः समर्थितः। पक्षः कदा समर्थितः? पक्षः सर्वदा सर्वथा समर्थितः। कया पक्षः सर्वदा सर्वथा समर्थितः? तया पक्षः सर्वदा सर्वथा समर्थितः। तया केषां पक्षः सर्वदा सर्वथा समर्थितः? तया मनुष्याणां पक्षः सर्वदा सर्वथा समर्थितः। तया मनुष्याणां कस्याः पक्षः सर्वदा सर्वथा समर्थितः? तया मनुष्याणां समानतायाः पक्षः सर्वदा सर्वथा समर्थितः। तया मनुष्याणां समानतायाः पुनश्च कस्याः पक्षः सर्वदा सर्वथा समर्थितः? तया मनुष्याणां समानतायाः स्वतन्त्रतायाः पक्षः सर्वदा सर्वथा समर्थितः। वाक्ये तया इति पदं कस्यै प्रयुक्तम्? वाक्ये तया इति पदं सावित्र्यै प्रयुक्तम्। मित्राणि, एतावता अस्माभिः 11 पाठस्य तृतीयः भागः पठितः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।